स एव परमाणु अर्णवः जपाकुसुमं गृहीत्वा प्रविशति। अर्णव नाम कश्चन एकः बालकः वर्तते। सः जपाकुसुमम् एकं रक्तपुष्पं वर्तते। तत्र जपाकुसुमं गृहीत्वा, ग्रह नवमगणस्य धातु वर्तते। अत्र पूर्वकालवाचक त्वान्त अव्ययः। अत्र अर्णव नाम कश्चन बालकः अस्ति। स बालक इति लघुबालक शिशु नास्ति। अर्णवः सः तु अष्टम्यां वा दशम्यां कक्षायां पठति इति चिन्तनमस्ति। अर्णवः जपाकुसुमं गृहीत्वा प्रविशति। अत्र त्वान्त अव्यय यदि दूरीकर्तुम् इच्छसि चेत् गृह्णाति प्रविशति च। तस्य पिता विज्ञानस्य प्राध्यापकः। कस्य पिता? अर्णवस्य पिता। पितृशब्दस्य प्रथमा एकवचनं पुल्लिङ्गी। विज्ञानस्य विशेषं ज्ञानं कर्मधारय समास वा प्रादि समास अपि उच्यते। अधिकं तु उपसर्गस्य अर्थं प्रप्रगत परापृष्ठम अपदूरम समसम्यक अनुअनुकूल अव अधः निसनिर निर्गत दुष्ट विविशिष्ट आपर्यन्तम एतादृशं भवति। अत्र तस्य पिता विज्ञानस्य प्राध्यापकः, प्रगतः अध्यापकः, प्रमुखः अध्यापकः वा अस्य अर्थः भवति। तेन अपि अत्र प्रादिसमास इति उच्यते। यत्र उपसर्गस्य विशेषणरूपं कार्यं भवति च एकः एव शब्दः अस्ति, तस्य उपसर्गस्य कश्चन अर्थः तत्र लेखनीयः, उपयुक्तः अर्थः लेखनीयः। तत्पश्चात् एव तत्र समासस्य अवतरणं भवति। अस्माकं बुद्ध्यनुसारं वा परिस्थित्यनुसारं तत्र समासे किमपि लेखनीयं भवति। विग्रहं तु केवलं परिस्थिति अनुरूपं भवति वा कदाचित् तत्र शास्त्रस्य नियमः तदेव भवति। एतादृशं किञ्चित् अस्ति अत्र। तर्हि तस्य पिता विज्ञानस्य प्राध्यापकः। अहं संस्कृतं पाठयामि। तस्य पिता किं पाठयति? विज्ञानं पाठयति। भवन्तां जीवनां मध्ये ये शिक्षकाः आगच्छन्ति ते सर्वे जीवने आगच्छन्तः शिक्षकाः ते सर्वे स्वस्वविषयेषु पारङ्गताः सन्ति। ते स्वविषयं योग्यरीत्या पाठयन्ति। अत्र सः पुस्तकपठने मग्नः। सः तत्सर्वनामस्य पुल्लिङ्गी प्रथमा एकवचनं पुस्तकपठने, पुस्तकस्य पठनं षष्ठीतत्पुरुषसमास। पठने पठ धातोः धातुसाधितनाम पुल्लिङ्गी सप्तमी एकवचनमत्र भवति। पुस्तकस्य पठनं तस्मिन् मग्नः। मस्ज षष्ठम गणस्य धातु वर्तते। तस्य कर्मभूधावि इति कृदन्त वर्तते। क्त प्रत्ययान्त कृदन्त मग्न। भस्ज भग्न, भस्ज मस्ज मस्ज मग्न, लस्ज लस्ज लग्न, भिन्न क्षुदक्षुण्ण। अत्र कर्मभूधावि तर्हि त प्रत्यय वर्तते, परन्तु सन्धि नियमानुसारेण अत्र भग्न लग्न मग्न इति शब्दं भवति। तर्हि यः सः पुस्तकपठने मग्नः, तस्य पार्श्वे उत्पीठिकायां सूक्ष्म ईक्षिका वर्तते। सूक्ष्मं ईक्ष्यते यया। सूक्ष्मा ईक्षिका न, अत्र कर्मधारय समास नास्ति। सूक्ष्मं ईक्ष्यते यया। अहं लिखामि अत्र सूक्ष्मं ईक्ष्यते यया। बहुव्रीहि समास अस्ति अत्र। यया सूक्ष्मम् ईक्ष्यते तस्य पार्श्वे उत्पीठिकायाम्। उत्पीठिका इति किमस्ति? टेबल। उत्पीठिकायाम् एका, उत्पीठिकायां मालायाम् इव तस्य अनुचलनं। सूक्ष्मेक्षिका वर्तते, विद्यते, भवति, अस्ति। समानार्थक्रियापदाः।
पितः पितृशब्दस्य पितः अस्माकम् उद्यानात् अस्माकम् अस्मत् सर्वनामस्य षष्ठी बहुवचनम् उद्यानात् उद्यान शब्दस्य पंचमी एकवचनं जपाकुसुमम् एकं विशिष्टं पंचषट् पर्णानाम् एव कुसुमं वर्तते तस्य वृक्षः उन्नतः दीर्घः छायावृक्षः वर्तते परन्तु स छायावृक्षः अतीव सुन्दरं पुष्पम् अस्मान् प्रयच्छति आनीतं मया जपाकुसुमम् आनीतम् अत्र प्रयोगः यदि परिवर्त्यते तर्हि मया शब्दस्य अहं भविष्यति अहं जपाकुसुमम् आनीतवान् एवं भवति पितः अस्माकम् उद्यानात् उद्यान शब्दस्य पंचमी एकवचनम् अस्ति अत्र विसर्ग त इति अक्षरस्य द भवति पुरतः मृदुव्यञ्जनम् अस्ति चेत् एवं लिखितं भवति अस्माकम् अत्र अस्माकं मध्ये म उपरि म कृते अनुस्वार किमर्थं नास्ति तस्य कारणमस्ति पुरतः स्वर वर्तते यदि पुरतः स्वरः अस्ति तर्हि म एव लेखनं भवति तस्य अनुस्वार न भवति मोनुस्वारः मस्य अनुस्वार भवति परन्तु पुरतः स्वर वर्तते उद्यानात् जपाकुसुमम् आनीतम् उद्यानात् इति कारक मध्ये पंचमी विभक्ति कारकम् अस्ति अपादान कारकम् अस्माकम् इति संबंधवाचकः जपाकुसुमम् इति कर्मवाचकं किम् आनीतवान् जपाकुसुमम् आनीतवान् कियन्तः सूक्ष्माः तस्य पराक्कणाः कियत् कियन्तौ कियन्तः पुल्लिंगी प्रथमा बहुवचनं सूक्ष्माः देवः देवौ देवाः तस्य परागकणाः परागनाम कणाः वा परागस्य कणाः षष्ठी तत्पुरुष समास How subtle are the pollen grains? सूक्ष्म ऐक्षिकया पश्य पिता विज्ञानस्य प्राध्यापकः तत्र सूक्ष्म ऐक्षिका अपि तत्र तस्य गृहे वर्तते अतएव सः पिता वदति सूक्ष्म ऐक्षिकया पश्य दृशपश्य लोट लकार मध्यम पुरुष एकवचनम तेषां तस्य तयोः तेषां षष्ठी बहुवचनं कणानां कण शब्दस्य षष्ठी बहुवचनं रचनां द्वितीया एकवचनं मालाम् इव शब्दं चलति अपि द्रष्टुं दृशपश्य क्रियापदस्य हेत्वर्थक तुमन्तव्ये द्रष्टुं शक्नोषि शक पंचमगण लट लकार मध्यम पुरुष एकवचनं सीथः थ स इति स स्थाने अत्र श भवति अश्नासि यज्जुहोषि शक्नोषि अर्णवः तथा करोति शक शक कतिगणः वर्तते शक पंचमगणः शक नु स्थाने अत्र नो भवति तर्हि सस्य श रूपान्तरणं भवति तर्हि शक्नोषि त्वं किं कर्तुं शक्नोषि अहं जलं पातुं शक्नोमि तर्हि अत्र लिखितमस्ति द्रष्टुं शक्नोषि तेषां कणानां रचनाम् अधुना विज्ञानस्य प्राध्यापकः सः कथं रचना भवति स्ट्रक्चर फॉर्मेशन कथं भवति इति कोऑर्डिनेशन कथम् अस्ति तत्र सेमीपोलार यूनिपोलार एतत् कथम् अस्ति तत् दर्शयति किं दृष्टं त्वया किं दृष्टम् अत्र प्रयोग परिवर्तने त्वं किम् अत्र दृष्टवान् इति लेखनं भविष्यति त्वं किं दृष्टवान् पुरुषः अस्ति चेत् दृष्टवान् स्त्री अस्ति चेत् दृष्टवती त्वं किं दृष्टवान् त्वया किं दृष्टं पितः अद्भुतं तत् अद्भुतम् इति श्रेष्ठम् आश्चर्यकारकं तत् सूक्ष्मकणेषु
सूक्ष्मं कणं तेषु सूक्ष्मेषु कणेषु कर्मधारय समास तस्य अंगानि तस्य तयोः तेषां तत्सर्वनामस्य षष्ठी एकवचनम् अंगानि अंगशब्दस्य प्रथमा बहुवचनं नपुंसकलिंगी वर्तते दृश्यन्ते दृशपश्य दृशपश्य प्रथमगणस्य लट् लकार कर्मवाच्यम् अस्ति अत्र कर्मवाच्य प्रथम पुरुष बहुवचनं तस्य अंगानि दृश्यन्ते अंगम दृश्यते अंगानि दृश्यन्ते कर्मणैव तत्र भेदः भवति कर्म यदि पुल्ले एकवचनी भवति तर्हि क्रियापदस्य स्वरूपमपि तादृशं परिवर्तते कुत्र कर्मवाच्ये अंगानि दृश्यन्ते अस्य कर्ता कः अस्ति यः पश्यति अर्णवः पश्यति अर्णवेन अंगानि दृश्यन्ते वा अर्णवः कथयति मया अंगानि दृश्यन्ते अहम् अंगानि पश्यामि अत्र अंगानि बहुवचनं यदि भवति तर्हि अपि पश्यामि इति किं भवति एकवचनं यतः अहं पश्यामि अर्णवः अर्णवः पिता वदति अर्णव एतानि पुष्पस्य अंगानि एतत् एते एतानि पुष्पस्य पुष्पशब्दस्य षष्ठी एकवचनम् अंगानि अंगशब्दस्य प्रथमा बहुवचनं नपुंसकलिंगी त्वं युष्मत्सर्वनामस्य प्रथमा एकवचनं सूक्ष्मईक्षिकया द्रष्टुं शक्नोषि द्रष्टुं दृशपश्य हेतुवर्थक तुमन्त अव्यय परंतु एतद् विश्वं परमाणुभ्यः निर्मितम् एतद् विश्वं केन निर्मितं परमाणुभ्यः परमाणोः परमाणुभ्यां परमाणुभ्यः परमाणुभ्यः विश्वं निर्मितं निरधिगमा तृतीय गणस्य धातु कर्मभूधावि नपुंसकलिंगी प्रथमा द्वितीया एकवचनं ते परमाणवः भानुः भानु भानवः प्रथमा बहुवचनं तु सूक्ष्म ईक्षकया सूक्ष्मं ईक्षते यया अपि न दृश्यन्ते सूक्ष्मेक्षिका शब्दस्य तृतीया एकवचनं मालया इव अपि न दृश्यन्ते एतानि पुष्पस्य अंगानि त्वं सूक्ष्मेक्षिकया द्रष्टुं शक्नोषि परन्तु एतद् विश्वं परमाणुभ्यः परमाणु तो अतीव लघु वर्तते तत्र जालगोलकम् अस्ति न वा एतादृशं किञ्चित् तत्र चिह्नं वर्तते तत्र एतादृशं किमपि अस्य अधुना षष्ठतमः भागः अत्र षष्ठतमः भागः यद् भवति तस्य यदि लेखनं कुर्मः तर्हि तेन तत्र षष्ठतमे भागे अणोः षष्ठतमः भागः अतीव लघु अणु अपि न दृश्यते तर्हि परमाणु तु न एव दृश्यते 1:6 एतादृशं तत्र 1:6 न एवं न 1/6 एतादृशं लघु वर्तते 15% वा 16% भविष्यति तत् तर्हि सूक्ष्मेक्षिकया अपि न दृश्यन्ते परमाणवः भानुशब्द इव चलति परमाणु परमाणु परमाणवः परमाणु नाम किम् अत्र अर्णवः सामान्य जिज्ञासया पृच्छति परमाणुः नाम किम् अस्तु कथयामि मुष्टिमात्रान् तण्डुलान् महानसतः आनय महानसः नाम स्वयं पाकगृहं मुष्टिमात्र मुष्टिः एव नित्यसमास मुष्टिमात्रान् द्वितीया बहुवचनं तण्डुलान् पुनः द्वितीया बहुवचनं महानसतः तः तस् प्रत्यय पुल्लिंगी प्रथमा एकवचनम् असभवति वा न पंचम्यर्थक महानसतः इति तस् प्रत्यय वर्तते तस् प्रत्यय किं दर्शयति पंचमी अर्थं दर्शयति पंचमी विभक्तेः अर्थं किम् अस्ति
अपादानं तत्र किमस्ति फ्रॉम सिंस आनय आ प्लस नीनय पूर्वकालवाचक आ प्लस नीनय लोट लकार मध्यम पुरुष एक वचनम अर्णवः तथा इति उक्त्वा ओके बाय सेइंग दिस उक्त्वा वच पूर्वकालवाचक त्वान्तव्यय पाकगृहात् पाकय गृहं चतुर्थी तत्पुरुष समास किचन he brings some rice from the kitchen. तंडुलान आनयति तंडुल शब्दस्य द्वितीया बहुवचनम आनयति आदिक नीनय लट लकार प्रथम पुरुष एक वचनम ओके एवं उक्त्वा स आनयति स्वीकरोतु भवान् भवान् स्वीकरोतु अत्र त्वं स्वीकुरु इति भवति अत्र त्वं स्वीकुरु भवान् स्थाने यदि त्वं भवति तर्हि त्वं स्वीकुरु भवान् स्वीकरोतु अधुना इमं तण्डुलं विभज अधुना नाम इदानीं साम्प्रतं सम्प्रति इमं इदं सर्वनामस्य षष्ठी नहीं इदं सर्वनामस्य द्वितीया एकवचनं भवति अत्र अयम इमौ इमे इमं इमौ इमान् अनेन आभ्यामेभि अस्मै आभ्यामेभ्यः इदं सर्वनामस्य वयं पुनराभ्यासं कुर्मः अस्मै आभ्यामेभ्यः अस्मात् आभ्यामेभ्यः अस्य अनयोः येषाम् अस्मिन् अनयोः येषु पिता वदति इमं तण्डुलं विभज वि अधिक भज धातोः लोट लकार मध्यम पुरुष एक वचनं भवति तु तामन्तु डैश तमत आनीयाव आम अत्र त्वं किं कुरु एतं तण्डुलं विभज तण्डुल तो अतीव लघु वर्तते तस्य पुनः लघु भाग यदि विभाजन भवति तर्हि अतीव लघु भविष्यति तद् हस्तेन अपि तस्य त्रोटनं न शक्यं पिता वदति अतएव सः चिन्तयति एतस्य त्रोटनं भागं कर्तुं कथं शक्यं भविष्यति परन्तु पिता कथयति करोतु अहं परमाणु विषये किञ्चित् कथयितुम् इच्छामि तस्य भागं करोतु तर्हि अस्मिन् पाठे किं किं दृष्टम् अस्माभिः अधुना पर्यन्तम् अर्णवः एकः बालकः वर्तते सः जपाकुसुमं गृहीत्वा गृहं प्रविशति पितरं दर्शयति पिता कथयति किं कुरु तत्र सूक्ष्म इक्षिका वर्तते तत्त्वं तस्मिन् दृष्ट्वा तस्याः माध्यमेन सूक्ष्मकणानां तेषां सूक्ष्मकणानां रचनां द्रष्टुं शक्नोषि तत्र यत् फॉर्मेशन वर्तते तत् फॉर्मेशन द्रष्टुं शक्नोषि पोलन ग्रेन्स फॉर्मेशन किं दृष्टं त्वया इति पितरा पृष्टे सति अहम् अद्भुतं दृष्टवान् इति सः वदति सूक्ष्माणि अङ्गानि पश्यामि पुनः सूक्ष्मेक्षिकया पुष्पस्य भागानि दृश्यन्ते परन्तु यदि परमाणुं द्रष्टुं शक्यं तर्हि तत् शक्यं न भवति इत्येव दर्शयन् सः पिता तं स्वपुत्रं कथयति एकं कार्यं कुरु महानसतः किञ्चित् तण्डुलम् आनय सः किञ्चित् दर्शयितुम् इच्छति सः यद् दर्शयितुम् इच्छति तद्वयम् आगामी अभ्यासवर्गे द्रक्ष्यामः तावत्पर्यन्तम् अभ्यासं कुर्वाणाः सर्वे इति अहं चिन्तयामि नमो नमः पुनः मिलामः।